श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 42 सर्गः। एवमुक्त्वा तु वचनं मारीचो रावणं ततः गच्छावेत्यब्रवीद्दीनः भयाद्रात्रिञ्चर प्रभोः। दृष्टश्चाहं पुनस्तेन शरचापासिधारिणा मद्वधोद्यतशस्त्रेण विनष्टं जीवितं च मे। न हि रामं पराक्रम्य जीवन् प्रतिनिवर्तते वर्तते प्रतिरूपोऽसौ यमदण्डहतस्य ते। किं नु शक्यं मया कर्तुं एवं त्वयि दुरात्मनि एष गच्छाम्यहं तात स्वस्ति तेस्तु निशाचर। प्रहृष्टस्त्वभवत्तेन वचनेन स रावणः परिष्वज्य सुसंश्लिष्टम् इदं वचनमब्रवीत्। एतच्छौण्डीर्ययुक्तं ते मच्छन्दवशवर्तिनः इदानीमसि मारीचः पूर्वमन्यो निशाचरः। आरुह्यतामयं शीघ्रं रथो रत्नविभूषितः मया सह तथा युक्तः पिशाचवदनैः खरैः। प्रलोभयित्वा वैदेहीं यथेष्टं गन्तुमर्हसि तां शून्ये प्रसभं सीताम् आनयिष्यामि मैथिलीम्। ततो रावणमारीचौ विमानमिव तं रथम् आरुह्य ययतुः शीघ्रं तस्मादाश्रममण्डलात्। तथैव तत्र पश्यन्तौ पत्तनानि वनानि च गिरींश्च सरितः सर्वाः राष्ट्राणि नगराणि च। समेत्य दण्डकारण्यं राघवस्याश्रमं ततः ददर्श सह मारीचः रावणो राक्षसाधिपः। अवतीर्य रथात् तस्मात् ततः काञ्चनभूषणात् हस्ते गृहीत्वा मारीचं रावणो वाक्यमब्रवीत्। एतत्तदाश्रमपदं दृश्यते कदलीवृतं क्रियतां तत्सखे शीघ्रं यदर्थं वयमागताः। स रावणवचः श्रुत्वा मारीचो राक्षसस्तदा मृगो भूत्वाश्रमद्वारे रामस्य विचचारः। स तु तद्रूपमास्थाय महदद्भुतदर्शनं मणिप्रवरशृङ्गाग्रह सितासितमुखाकृतिः रक्तपद्मोत्पलमुखः इन्द्रनीलोत्पलश्रवाः किञ्चिदभ्युन्नतग्रीवः। इन्द्रनीलदलाधरः। कुन्देन्दुवज्रसङ्काशम् उदरं चास्य भास्वरम् मधूकनिभपार्श्वश्च पद्मकिञ्जल्कसंनिभः। वैडूर्यसङ्काशखुरः तनुजङ्घः सुसंहतः। इन्द्रायुधसवर्णेन पुच्छेनोर्ध्वं विराजता मनोहरः स्निग्धवर्णः रत्नैर्नानाविधैर्वृतः। क्षणेन राक्षसो जातः मृगः परमशोभनः वनं प्रज्वलयन् रम्यं रामाश्रमपदं च तत्। मनोहरं दर्शनीयं रूपं कृत्वा स राक्षसः प्रलोभनार्थं वैदेह्याः नानाधातु विचित्रितम्। विचरन् गच्छते तस्मात् शाद्वलानि समन्ततः। रूप्यैर्बिन्दुशतैश्चित्रः भूत्वा स प्रियदर्शनः विटपीनां किशलयान् भङ्क्त्वादन् विचचारः। कदलीगृहकं गत्वा कर्णिकारानितस्ततः समाश्रयन्मन्दगतिः सीता सन्दर्शनं तथा। राजीवचित्रपृष्ठः स विराजमहामृगः रामाश्रमपदाभ्यासे विचचार यथा सुखम्। पुनर्गत्वा निवृत्तश्च विचचार मृगोत्तमः गत्वा मुहूर्तं त्वरया पुनः प्रतिनिवर्तते। विक्रीडंश्च क्वचिद् भूमौ पुनरेव निषीदति आश्रमद्वारमागम्य मृगयूथानि गच्छति। मृगयूथैरनुगतः पुनरेव निवर्तते सीतादर्शनमाकाङ्क्षन् राक्षसो मृगतां गतः। परिभ्रमति चित्राणि मण्डलानि विनिष्पतन् समुद्वीक्ष्य च ते सर्वे मृगाह्यन्ये वनेचराः उपागम्य समाघ्राय विद्रवन्ति दिशो दश। राक्षसः सोऽपि तान् वन्यान् मृगान् मृगवधेरतः प्रच्छादनार्थं भावस्य न भक्षयति संस्पृशन्। तस्मिन्नेव ततः काले वैदेही शुभलोचना कुसुमापचयव्यग्रा पादपानभ्यवर्तत। कर्णिकारानशोकांश्च चूतांश्च मदिरेक्षणा कुसुमान्यवचिन्वन्ति चचाररुचिनानना। अनर्हारण्यवासस्य सा तं रत्नमयं मृगं मुक्तामणिविचित्राङ्गं ददर्श परमाङ्गना। सा तं रुचिरदन्तोष्ठी रूप्यधातु तनूरुहं विस्मयोत्फुल्लनयना। सस्नेहं समुदैक्षत। स च तां रामदयितां पश्यन्मायामयो मृगः विचचार पुनश्चित्रं दीपयन्निव तद्वनम्। अदृष्टपूर्वं तं दृष्ट्वा नानारत्नमयं मृगं विस्मयं परमं सीता जगामजनकात्मजा। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 42 सर्गः।